श्रीराघवेन्द्रस्तोत्रम्। श्रीपूर्णबोधगुरुतीर्थपयोब्धिपारा कामारिमाक्षविषमाक्षशिरस्पृशन्ति पूर्वोत्तरामिततरङ्गचरत्सुहंसा देवाळिसेवितपराङ्घ्रिप्रयोजलग्ना जीवेशभेदगुणपूर्तिजगत्सुसत्त्वा नीचोच्चभावमुखनग्रगणैः समेता दूर्वाद्यजापतिगिळै गुरुराघवेन्द्र वाग्देवता सरिदमुं विमलीकरोतु। श्रीराघवेन्द्र सकलप्रधाता स्वपादकञ्जद्वयभक्तिमद्भ्यः अघाद्रिसम्भेदनदृष्टिवज्रः क्षमा सुरेन्द्रोऽवतु मां सदायं। श्रीराघवेन्द्रो हरिपादकञ्ज निषेवणाल्लब्धसमस्तसम्पत् देवस्वभावो दिविजद्रुमोऽयम् इष्टप्रदो मे सततं स भूयात्। भव्यस्वरूपो भवदुःखतूला सङ्घाग्निचर्यसुखधैर्यशाली समस्तदुष्टग्रहनिग्रहेशो दुरत्ययोपप्लवसिन्धुसेतुः निरस्तदोषो निरवध्यवेशः प्रत्यर्थिमूकत्वनिधानभाषः विद्वत्परिज्ञेयमहाविशेषो वाग्वैखरी निर्जितभव्यशेषः सन्तानसम्पत्परिशुद्धिभक्ति विज्ञानवाग्देहसुपाठवादीन् दत्त्वा शरीरोत्तसमस्तदोषान् हत्वा स नो व्याद्गुरुराघवेन्द्रः। यत्पादोदकसञ्चयः सुरनदिमुख्यापगा साधिता सङ्ख्यानुत्तमपुण्यसङ्गविलसत्प्रख्या तपुण्यवहः दुस्तापत्रयनाशनो भुवि महा वन्द्यासुपुत्रप्रदो व्यङ्ग्यस्वङ्गसमृद्धिधो ग्रहमहापापपहस्तं श्रये यत्पादकञ्जरजसा परिभूषिताङ्ग यत्पादपद्ममधुपायितमानसाये यत्पादपद्मपरिकीर्तनजीर्णवाचा तद्दर्शनं दुरितकाननदावभूतम् सर्वतन्त्रस्वतन्त्रोऽसौ श्रीमद्मतवर्धनः विजयीन्द्रकराब्जोत्तसुधीन्द्रवरपुत्रकः श्रीराघवेन्द्रो यतिराट् गुरुर्मे स्याभयापहः ज्ञानभक्तिसुपुत्रायु यशश्रीपुण्यवर्धनः प्रतिवादिजयं स्वान्तभेदचिह्नादरो गुरु सर्वविद्याप्रवीणोऽन्यो राघवेन्द्रान्न विद्यते। अपरोक्षीकृतश्रीश समुपेक्षितभावजः अपेक्षितप्रदातान्यो राघवेन्द्रान्न विद्यते। दया दाक्षिण्यवैराग्य वाक्पटावमुखाङ्कितः शापानुग्रहशक्तोऽन्यो राघवेन्द्रान्न विद्यते। अज्ञानविस्मृतिभ्रान्तिसंशय पस्मृतिक्षयः तन्द्राकम्पवचकौण्ठ्यमुखाये चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः। ॐ श्रीराघवेन्द्राय नमः इत्याष्टाक्षरमन्त्रतः जपिताद्भावितान्नित्यम् इष्टार्थ सुर्न्यसंशयः हन्तु न कायजान् दोषा। नात्मात्मीयसमुद्भवान् सर्वनपि पुमर्थांश्च ददातु गुरुरात्मवित् इति कालत्रये नित्यं प्रार्थनां या करोति सः। इहामुत्राप्तसर्वेष्टो मोदते नात्र संशयः। अगम्यमहिमा लोके राघवेन्द्रो महाशयः। श्रीमद्वमतदुग्धाब्धिचन्द्रोऽवतु सदा नगः। सर्वयात्राफलावाप्तै यथाशक्ति प्रदक्षिणं करोमि तव सिद्धस्य बृन्दावनगतं जलं शिरसा धारयामद्य सर्वतीर्थफलाप्तये। सर्वाभीष्टार्थसिद्ध्यर्थं नमस्कारं करोम्यहं तव सङ्कीर्तनं वेदशास्त्रार्थज्ञानसिद्धये। संसारे क्षयसागरे प्रकृतितो गाधे सदा दुस्तरे। सर्वावद्यजलग्रहैरनुपमैः कामादिभङ्गाकुले नानाविभ्रमदुर्भ्रमे मितभयस्तोमादिफेनोत्कटे। दुःखोत्कृष्टविषे समुद्धर गुरो मामग्नरूपं सदा। राघवेन्द्रगुरुस्तोत्रं या पठेद्भक्तिपूर्वकं तस्य कुष्ठादिरोगाणां निवृत्तिस्त्वरया भवेत्। अन्धोऽपि दिव्यदृष्टिः साध्येडमुखोऽपि वाक्पतिः पूर्णायुपूर्णसमाप्तिः स्तोत्रस्यास्य जपाद् भवेत्। यः पिभेज्ज्वलमेतेन स्तोत्रेणैवाम्बिमन्त्रितं तस्य कुक्षिगता दोषा सर्वे नश्यन्ति तत्क्षणात्। यद्बृन्दावनमासाद्य पङ्गुः कञ्जोऽपि वा जनः स्तोत्रेणानेन यः कुर्यात् प्रदक्षिणनमस्कृति स जङ्घालो भवेदेव गुरुराजप्रसादतः। सोमसूर्योपरागे च पुष्यार्कादिसमागमे योऽनुत्तममिदं स्तोत्रमष्टोत्तरशतं जपेत् भूतप्रेतपिशाचादिपीडा तस्य न जायते। एतत् स्तोत्रं समुच्चार्य गुरुर्वृन्दावनान्तिके दीपसंयोजनाज्ञानं पुत्रलाभो भवेद्ध्रुवं। परवादी जयो दिव्या ज्ञानभक्तिदिवर्धनं सर्वाभीष्टप्रवृद्धिस्य नात्र कार्या विचारणा। राजचोरमहाव्याघ्र सर्पनक्रादिपीडनं न जायतेऽस्य स्तोत्रस्य प्रभावान्नात्र संशयः। यो भक्त्या गुरुराघवेन्द्रचरणा द्वन्द्वं स्मरन् यः पठेत् स्तोत्रं दिव्यमिदं सदा न हि भवेत् तस्या सुखं किञ्चन। किं तिष्ठ्वार्थसमृद्धिरेव कमलनाथप्रसादोदयात्। कीर्तिर्दिग्विदिता विभूतिरतुला साक्षी हयस्योऽत्र हि। इति श्रीराघवेन्द्रार्य गुरुराजप्रसादतः कृतं स्तोत्रमिदं पुण्यं श्रीमद्भिर्यप्पणाभिधैः। पूज्याय राघवेन्द्राय सत्यधर्मरताय च भजतां कल्पवृक्षाय नमतां कामधेनवे। आपदामौलिपर्यन्तं गुरुणामाकृतिं स्मरेत् तेन विघ्ना प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। दुर्वादिद्वान्तरवये वैष्णवेन्दीवरेन्दवे श्रीराघवेन्द्रगुरुवे नमोऽत्यन्तदयाळवे। मूकोऽपि यत्प्रसादेन मुकुन्दशयनायते राजराजायते रिक्तो राघवेन्द्रं तमाश्रये। इति श्री अप्पण्णाचार्यविरचितं श्रीराघवेन्द्रस्तोत्रं सम्पूर्णम्।